विष्णवे नमः नमोऽस्य विशेष मध्ये श्रवणकरतः विष्णुस्तुति ओङ्काररूप ब्रह्मा स्वरूपक गदाधर जगदाधार ते नमोस्तुते क्षिणस्तं नक्षरसि नारायण नरोत्तम नवनीरधरश्याम नमस्ते पादाब्ज मोहव्यूह विमोहन मोदेनात्मस्वरूपेण मोदिताय नमस्तु ते भजताम्भवनाशाय भव्योदधिशयाय च भवाय भववक्ताय नमस्ते भवलक्षणः गगनालक्षरूपाय गगनव्याप्तिकारिणे गरिष्ठाय गरीशाय गहनाय नमोऽस्तु ते वर्णार्थाय वन्दनीयप्रदाय च वरबीजप्रबीजाय वरहन्त्रै नमोऽस्तु ते तेजप्रसादरूपाय तेजरूपाय तेजसे तेजप्रदीप्तलोकाय नमस्ते तेजसात्मने वाणीनाथाय बालाय वायुरूपाय वाहिने बान्धवाय बलत्पाहु बलयुक्ताय ते नमः सुखाय सुखगम्याय सुदक्षाय सुखात्मने सुन्दरत्वसमुद्रैकदेशदेशाय ते नमः देशदेशकरूपाय देशाय देशकाय च देवत्रिकोटिदेहाय देवदेहाय ते नमः वामदेवस्वरूपाय वामनाय नमो नमः वारातनवे बाल वा ते नमो नमः यज्ञयज्ञाय यज्ञाय यजमानाय ते नमः यजुरादिपिते यष्टव्याय नमो नमः